शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम। मैं सहायक प्रोफेसर डॉक्टर धर्मेंद्र तिवारी, वेद विभाग जूथालाल संस्कृत महाविद्यालय मझवलिया पश्चिमी चंपारण। मैं चरणव्यूह में वर्णित वेद परंपरा के अनुसार इतिहास और पुराण के बारे में विचार विमर्श करने जा रहे हैं, जो कि शास्त्रीय प्रतिष्ठा तृतीय वर्ष में पढ़ाई जाती है। आज हम लोग जो है सो वेद के इतिहास और पुराण के बारे में विचार विमर्श करेंगे। तो वेदानां चतुर्धा विस्तार अर्थात शुक्ल यजुर्वेद कृष्णत्वेन पुनर्विभागो जजुषां संप्रदाय द्वैविध्यं चेति विषया आख्यायन व्याजेन भ्रीशं पुराणेषु विवेचिता। अतः तददृशा एवात्र विषयः समाधातुं निश्चेतुं च शक्यन्ते। पुराणकस्मिन् अप्याव्याख्याने ऐतिह्ये चर्चायां वा परस्परं महद्वैभिन्यं प्राप्यते। तस्माद् मूल विषय विवेचने विसंगतसमुद्भवन्ति। पुराणानां सैद्धान्तिक अध्ययन परंपरा बहुकालाद् विशृंखलिताधुनापि लुप्तप्राया वर्तते। अतएव युक्ति तर्क तारतम्य विरहितानां विषयाणां समाधानं न सुकर्म। प्राचीन काले शास्त्रान्तराणामिव पुराणामपि अध्ययनस्य विचार पुरस्सर परंपरा प्रचलिता सिद्धिति। संकेतरूपेण पुराणेष्वेवोक्तेनावबुध्यते। प्रादुर्भावशाखा विस्तार विषयोक्तिवमेव पुराणेषु बहुविधा दृश्यते। वयं विषयान्येतान् पुराणोक्त विवरणानुसारेण विचारयामः। एतेषु प्रायशः संवाप्त प्रमाण सरणिकाः शेषाश्च प्रकल्पिताः। कतिपये मृग्यमूला अनुसन्धातृभिर्द्विवद्भिस्तत्र लोकप्रदानेन पन्था उद्घाटनीयः। विभजनं शाखा विस्तारस्य प्रत्येकं द्वापरस्य युगस्य वसाने वेदश्चतुर्धा विभज्यन्ते व्यासेन। कतियुगे यथा काल मद्धृतॄणां प्रमादवशाद् वा साधनानां भावेन हेतुना वेद शाखा क्रमशो लुप्यन्ते। तथापि विलुप्त शाखानां पाठा कैश्चिद् ऋषि संरक्षन्त इति मन्तव्यमेव भवति। पुराण परंपराया ऋषियो हि दीर्घारायुष्य साम्प्रतिक मानवैः सर्वथा भिन्ना स्वजीवन वृत्तौ व्यवहारे च भवन्तीति पुराणाध्ययनेनावगम्यते। अतएव वेदाध्यायिनस्तत्त्वदृशो महर्षयो जनसामान्यस्यावगमनं किमु वा दर्शनमपि न सम्भाव्यते। तत् पुराणारण्ये तपस्यरन्ति। कलिसमाप्तौ सत्ययुगे चात्मानुरूपं वातावरणं सम्प्राप्य मानवा दृष्टिपथम् अवतरन्ति। तस्मिन् काले योग्यान् सुपात्र शिष्यानवगत्य स्वीसंरक्षित वेदराशिमध्यापयन्ति पुनः प्रचारयन्ति चैव। प्रत्येक कल्प महर्षे वेदव्यासस्याविर्भावात् पूर्वभवे काले समग्र शाखा परिवृह्णितस्य वेदचतुष्टयस्य अध्यायमेकस्या व्यक्त्या कर्तुपार्जत
इत्यस्ति पुराणसम्मतं वेदचतुष्टयाध्ययनं वेदक्रमेण शाखाक्रमेण वा अपितु यज्ञप्रक्रियाक्रमेण सुवचं भवति। एकस्मिन् मन्त्रे शाखा विधिभेदेन कियन्ता पाठाः कया आनुपूर्व्य कियतां मन्त्राणां न्यूनाधिक्येन सन्तीति परिज्ञानमेकस्यैव जनस्य मेधाशक्तिवशिष्टेन सम्भवति। यथेदङ्कालेऽपि मुद्रितग्रन्थेषु टिप्पण्यादिभिः पाठान्तरादीनां परिज्ञानं भवति। यथा वा सहस्राद्यवधानिनां सन्निधानं मध्यत्वेऽपि दृश्यते। यद्यपीवं विधाय अध्ययनशैल्याः स्मृतिविशेषताया वा न पुराणेषु स्पष्टमुल्लेखः, परन्तु प्रातिशाख्यादिग्रन्थानामेक शाखामूलकेन प्रणयनेनेदं प्रमाणितं भवति। यद्येकमेवाचार्या ऋषिर्वा समस्तानामनेकानाकासां शाखानां पाठक्रमानुपूर्व्या परम्परायाश्च विज्ञाता भवति स्म। अध्यापनविधावेकरूपे वेदरासौ चतुर्णं मृगजयुः सामाथर्वणाम् अस्तित्वं किं रूपं सम्भवति इति विचारणीयं। सर्वत्र वेदानां चतुर्सङ्ख्यया परिगणनं प्रसिद्धया आदिपुरुषस्य ब्राह्मणोऽपि चतुर्णामेव वेदानाम् स्मरणम् स्मर्यते चेत्तैनैकात्मवेदाध्ययनस्य मतमिदं व्याहन्यतेति वाच्यम्। अत्र जागिकदृष्ट्या समाधानं सुलभम्। ततस्यैव मुत्प्रेक्षणं होत्र प्रतिपादिकं वेदांश मृग वेदसंज्ञया अथर्व प्रतिपादिकं वेदभागं यजुर्वेदाविधानेन अदगात्र प्रतिपादिकं वेद शब्दराशिं सामवेद समाख्यया ब्रह्मत्वरक्षाकर्मणोश्च प्रतिपादिकं वेद मंत्र गणमथर्वः नामधेयेन पूर्वमाचार्या समुपादिदिषुः चतुर्णां जगत्कुलितिजां नामकर्मानुसारं वेदस्वरूपचतुष्टयस्य ऋग्वेदे प्रतिपदमुक्तत्वान्त मतस्यास्य मान्यत्वस्य न संदेहो युज्यते। समग्रमेकं वेदं महर्षिवेदव्यासस्य चतुर्धा विव्यासः यज्ञीय कर्तव्यक्रमेणैव तद विभजनं न किल शाखात्मकमासीत्। प्रत्येकमपि वेदः स्वसंबद्ध समग्र शाखा ज्ञानयुक्ता एकरूप एव आसीत्। व्यासस्यैक्रमेकं वेद प्रत्येकं शिष्याय समध्यापयत्। चतुर्णामेतेषां प्रामुख्यं भजतां शिष्याणामध्यापनं प्रणालिका द्विप्रकारा प्राचलन्। प्रथमायां सर्वशाखाभेदज्ञापकस्यैव वेदस्य संहितारूपेण बहुकालं यावत् शिष्यपरम्पराया मध्यापनं भूत। कालान्तरे च गुरुभिर्भिन्नवर्गेषु शाखासंहिता विभज्य शिष्याणां धारणाशक्तिमभिलक्ष्यै शाखापाठाध्यापनक्रमेण वेदराशि उपदिष्टः। द्वितीयस्याश्च प्रणालिकायां वेदव्यास शिष्येणैव शाखा वर्गीकृत्य स्वशिष्येभ्यो भिन्नभिन्नशाखावर्गाः समध्यापिताः। तथा कालान्तरेण वर्गाचार्यैस्तैः शिष्याणां धारणाशक्तिमाधृत्य पृथक् पृथक् शाखापाठस्तेभ्यः अस्पष्टमुपदिष्टः। शुक्लयजुर्वेदिनो याज्ञवल्क्यस्य द्वितीय प्रणालिक या प्रवचनं कर्तृत्वं तर्क्यते। यतो हि तेन शुक्लयजुर्वेदस्य 15 शाखानाम् अध्ययनम् एकमया संहिताया कृतम्। स्वयमेव च स प्रत्येक शाखा पाठं 15 शिष्येभ्यः पृथक् पृथक् उपदिदेश। भागवतोक्त्या इदमपि ध्वत्यन्ते इति